श्रूयते वा वैष्णवी? आं श्रूयते महोदय। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ माहेश्वराणि सूत्राणि अ इ उन् ऋलृक् ए ओङ् ऐ औच् हयवरट् लण् ञमगणनं जभै घडदश ख फ छ ट त चटतौ कपै शससर्हल् इति माहेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्रपाठः। चतुर्थोऽध्यायः। द्वितीयः पादः। धन्वयोपधाद्वि धन्वयोपधाद्वि प्रस्थपुरवहन् वहान्ताच्च प्रस्थपुरवहान्ताच्च रोपध्येतोः प्राचाम् रोपधेतोः जनपद जनपदतदवद्योश्च जनपदतदवध्योश्च अवृद्धादपि बहुवचनविषयात् अवृद्धादपि बहुवचनविषयात् कच्छाग्निवक्त्रवर्तोत्तरपदात् कच्छाग्निवक्त्रवर्तोत्तरपदात् धूमादिभ्यश्च धूमादिभ्यश्च नगरात् कुत्सनप्रावीण्ययोः नगरात् कुत्सनप्रावीण्ययोः अरण्यान्मनुष्ये विभाषा कुरु युगन्धराभ्याम् मद्रवृज्योः कन् मद्रवृज्योः कन् कोपधादन् कोपधादन् कच्छादिभ्यश्च मनुष्यतत्स्थयोर्वै मनुष्यतत्स्थयोर्वै अपदातौ साल्वात् गोयवाग्गोश्च गोयवाग्गोश्च गर्तोत्तरपदाच्छः गहादिभ्यश्च प्राचाङ्कटादेः राज्ञः कच वृद्धादकेकान्तकोपधात् कन्थापलदनगरग्रामहृदोत्तरपदात्
कन्थापलदनगरग्रामहृदोत्तरपदात् कन्थापलदनगरग्रामहृदोत्तरपदात् पर्वताच्च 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 विभाषा मनुष्ये विभाषा मनुष्ये विभाषा मनुष्ये कृकणपर्णाद् भारद्वाजे कृकणपर्णाद् भारद्वाजे कृकणपर्णाद् भारद्वाजे तेन सास्मिन्नैक्रमादिभ्यो जनपदे द्युप्रागपाग्धन्ववृद्धात् पञ्च तेन सास्मिन्नैक्रमादिभ्यो जनपदे द्युप्रागपाग्धन्ववृद्धात् पञ्च तेन सास्मिन्नैक्रमादिभ्यो जनपदे द्युप्रागपाग्धन्ववृद्धात् पञ्च इति पाणिनीयसूत्रपाठे चतुर्थाध्याये द्वितीयः पादः इति पाणिनीयसूत्रपाठे चतुर्थाध्याये द्वितीयः पादः इति पाणिनीयसूत्रपाठे चतुर्थाध्याये द्वितीयः पादः इदानीं श्रूयते वा वैष्णवी? आं श्रूयते महोदय। मध्ये तद् आडियो गतम्। अस्तु, अद्य अत्रैव समापयामः। अद्य अस्माकम् अमरकोशस्य अन्तिमकक्षा वर्तते, तत्र गच्छामः। तत्र कार्याणि सन्ति, तत्र गच्छामः। येनाक्षरसमां नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। धन्यवादाः सर्वेभ्यः। राम राम राम। One important announcement. From Monday, there will be a new meeting link that we will be sending. It will not be through GoToWebinar. It will be through GoToMeeting. Similar interface, but only one good thing about GoToMeeting is you will all be able to show your webcam when you are chanting, and you will all be able to unmute yourself by yourself. So that is one good thing about GoToMeeting. It may be good or bad, but I think you are all a matured audience, so you will be able to practice the mute unmute properly. So there will be a mail which will be a link or something which will come, based on which you can attend the Ashtadhyayi class through GoToMeeting and not GoToWebinar. This is only for Ashtadhyayi class from Monday. You will get a mail on this. Dhanyavadaha.